पंच परमेष्ठी भगवान की जय। आदिम ब्रह्मा आदिम तीर्थंकर श्री आदिनाथ भगवान की जय। परम पूज्य भिक्षु ज्ञान उपयोगी आचार्य गुरुवर श्री वसुनंदी जी महाराज की जय। भगवत जन सेनाचार्य कृत श्री जन सहस्रनाम स्तोत्रम। स्वयं भुवि नमस्तुभ्यमुत्पाद्यात्मानमात्मनि स्वात्मनैव तथोद्भूत वृत्तये चिन्त्यवृत्तये नमस्ते जगतां पति लक्ष्मी भर्त्री नमोस्तुते विदाम्बर नमस्तुभ्यं नमस्ते वदताम्बरः कर्मि शत्रुहरणं देव मामनन्ति मनीषिणः त्वामानमत्सुरे मौलि भामालभ्यर्चितक्रमं ध्यानदुर्घणि निर्भिन्न घनिघाती महातरुः अनन्त भवसन्तान जयादासीदनन्ति चित् त्रैलोक्य निर्जया वाप्त दुर्दर्पमति दुर्जयं मृत्युराजं विजित्यासि जन्मृत्युञ्जयो भवान्। विधूताशेष संसार बन्धनो भव्य बान्धवः त्रिपुरारिस्त्वमीशोऽसि जन्म मृत्यु जरान्तिकृत् त्रिकाल विजयाशेष तत्त्वभेदात्रिधोत्थितं केवलाख्यं दधच्चक्षुस्त्रिनेत्रोऽसि त्वमीशिता त्वामन्धिकान्तकं प्राहुः मोहान्धासुरमर्दनात् अर्धं तेनारयो यस्मादर्धनारीश्वरोऽस्यतः शिवः शिवपदाध्यासा दुरितारिहरो हरः शङ्करः कृतशं लोके शम्भवस्त्वं भवन् सुखी वृषभोऽसि जगज्येष्ठ पुरुः गुणोदये नाभियो नाभिसम्भूते ऋक्ष्वाकुकुलनन्दनः त्वमेकः पुरुषस्कन्धस्त्वं द्विलोकस्य लोचने त्वं त्रिधा बुद्धिसन्मार्गस्त्रिज्यस्त्रिज्यानधारकः चतुः शरणिमाङ्गल्य मूर्तिस्त्वं चतुरस्रधि पञ्चब्रह्ममयो देव पावनस्त्वं पुनीहि माम् स्वर्गावतारिणे तुभ्यं सद्योजातात्मने नमः जन्माभिषेकवामाय वामदेव नमोऽस्तुते सन्निष्क्रान्तावघोराय परं प्रशममीयुषे केवलज्ञानसंसिद्धा विशालाय नमोऽस्तुते पुरस्तत् पुरुषत्वेन विमुक्तपदभाजिने नमस्तत् पुरुषावस्थां भाविनीं ते विभ्रति ज्ञानावरणनिर्हासा नमस्ते नन्दिचक्षुषे दर्शनावरणोच्छेदा नमस्ते विश्वदृश्वनि नमो दर्शनमोहाग्नि क्षायिकामलदृष्टये नमश्चारित्रमोहाग्नि विरागाय महौञ्जसे नमस्ते नन्दिवीर्याय नमो नन्तसुखात्मने नमस्ते नन्तलोकाय लोकालोकवलोकिने नमस्ते नन्तदानाय नमस्ते नन्तलब्धये नमस्ते नन्तभोगाय नमो नन्तोपभोगिने नमः
ऋषये नमः परमविद्याय नमः परमतच्छिदे नमः परमतत्त्वाय नमस्ते परमात्मने नमः परमरूपाय नमः परमतेजसे नमः परममार्गाय नमस्ते परमेष्ठिने परमतेजसे धाम्ने परमज्योतिषे नमः नमः पारे तमः प्राप्त धाम्ने परतरात्मने नमः क्षीणकलङ्काय क्षीणगन्ध नमोऽस्तुते नमस्ते क्षीणमोहाय क्षीणदोषाय ते नमः नमः सुगतये तुभ्यं शोभनां गतिमीयुषे नमस्ते तीन्द्रियज्ञान सुखायानिन्द्रियात्मनि कायबन्धन निर्मोक्षादकायाय नमोऽस्तुते नमस्तुभ्यमयोगाय योगिनामधियोगिने अवेदाय नमस्तुभ्यमकषायाय ते नमः नमः परमयोगीन्द्र वन्दिताङ्घ्रिद्वयाय ते नमः परमविज्ञान नमः परमसंयमः नमः परमदृष्ट परमार्थाय ते नमः नमस्तुभ्यमलेशाय शुक्ललेशांशकस्पृशे नमो भवीतरावस्था व्यतीताय विमोक्षिणे सञ्जि त्वयावस्था व्यतिरिक्तामलात्मने नमस्ते वीतसंज्ञाय नमः क्षायकदृष्टये अनाहाराय तृप्ताय नमः परमभाजुषे व्यतीताशेषदोषाय भवाप्तिः पारमीयुषे अजराय नमस्तुभ्यं नमस्ते वीतजन्मने अमृतेव नमस्तुभ्यमचलायाक्षरात्मने अलमास्तां गुणस्तोत्र मनन्तास्तावका गुणः त्वां नाम स्मृतिमात्रेण पर्युपासीष्यामहि एवं स्तुत्वा चिनं देवं भक्त्या परमया सुधी पठेदष्टोत्तरं नाम्ना सहस्रं पापशान्तये इति प्रस्तावना। प्रसिद्धाष्टसहस्रेऽथ लक्षणं त्वां गिरां पतिं नाम्नामष्टसहस्रेण तोष्टुमोऽभीष्टसिद्धये श्रीमान् स्वयंभूर्वैश्वः शम्भवः शम्भुरात्मभुः स्वयं प्रभः प्रभुर्भोक्ता विश्वभूरपुनर्भवः विश्वात्मा विश्वलोकेशो विश्वतश्चक्षुरक्षरः विश्वविद् विश्ववेदेशो विश्वयोनिरनश्वरः विश्वदृष्ट्वा विभुर्धाता विश्वेशो विश्वलोचनः विश्वव्यापी विधिर्वेदा शाश्वतो विश्वतो मुखः विश्वकर्मा जगज्येष्ठो विश्वमूर्तिर्जिनीश्वरः विश्वदृक् विश्वभूतेषु विश्वज्योतिरनीश्वरः जिनो जिष्णुरमेयात्मा विश्वेदीशो जगत्पतिः अनन्तजितचिन्त्यात्मा भव्यबन्धुरबन्धनः युगादि पुरुषो ब्रह्मा पञ्चब्रह्ममयः शिवः परतरः सूक्ष्मः परमेष्ठी सनातनः
स्वयं ज्योतिरजो जन्म ब्रह्म योनिरयो निजः मोहारी विजयी जेता धर्मचक्री दयाध्वजः प्रशान्तारीरनन्तात्मा योगी योगीश्वराचितः ब्रह्मविद्ब्रह्म तत्त्वज्ञो ब्रह्मोऽद्याविद्यतीश्वरः शुद्धो बुद्धः प्रबुद्धात्मा सिद्धार्थः सिद्धशासनः सिद्धः सिद्धान्तविध्येयः सिद्धिसाध्यो जगद्धितः सहिष्णु रच्युतोऽनन्तः प्रभविष्णुर्भवोद्भवः प्रभूष्णु रजरोचर्यो भ्राजिष्णुर्धीश्वरो व्ययः विभाव सुरसम्भूष्णुः स्वयं भूष्णुः पुरातनः परमात्मा परं ज्योतिस्त्रिजगत्परमेश्वरः। इति श्रीमदादिशतनामधारक श्री आदिनाथजिनेन्द्राय नमो नमः। दिव्य भाषा पतिर्दिव्यः पूतवाक्पूतशासनः पूतात्मा परं ज्योतिर्धर्माध्यक्षोदमीश्वरः श्रीपतिर्भगवानर्हन् नरजा विरजः शुचिः तीर्थकृत्केवलीशानः पूजारस्नातकोमलः अनन्तदीप्तिर्ज्ञानात्मा स्वयं बुद्धः प्रजापतिः मुक्तः शक्तो निराबाधो निष्कलो भुवनेश्वरः निरञ्जनो जगज्योतिर्निरुक्तोक्तिरनामयः अचलस्थितिरक्षोभ्य कूटस्थस्थानुरक्षयः अग्रणी ब्राह्मणी नेता प्रणीता न्यायशास्त्रकृत् शास्त्राधर्मिपतिर्धर्म्यो धर्मात्मा धर्मतीर्थकृत् वृषध्वजो वृषाधीशो वृषकेतुर्वृषायुधः वृषो वृषपतिर्भर्ता वृषभाङ्को वृषोद्भवः हिरण्ये नाभिर्भूतात्मा भूतभृद्भूतभावनः प्रभवो विभवो भास्वान् भवो भावो भवान्तिकः हिरण्यगर्भः श्रीगर्भः प्रभूत विभवो भव स्वयं प्रभो प्रभूतात्मा भूतनाथो जगत्पतिः सर्वादि सर्वदृक् सार्वः सर्वज्ञः सर्वदर्शनः सर्वात्मा सर्वलोकेशः सर्वविद् सर्वलोकजय सुगतिः सुश्रुतः सुश्रुत सुवाक् सूरिर्बहुश्रुतः विश्रुतः विश्वतः पादो विश्वशीर्षः शुचिश्रवः सहस्रशीर्षः क्षेत्रज्ञः सहस्राक्षः सहस्रपात् भूतिभव्ये भवद्भर्ता विश्वविद्यामहेश्वरा। ओम ह्रीं ह्रीं श्री दिव्यादिशतनामधारक श्री आदिनाथजिनेन्द्राय नमो नमः। स्थिविष्टस्थिविरोचिष्ठः पृष्ठः प्रेष्ठो वरिष्ठिति स्तेष्टगरिष्ठो बहिष्ठः श्रेष्ठोऽनिष्ठो गरिष्ठिः विश्वभृत् विश्वसृट् विश्वे विश्वभुग् विश्वनायकः विश्वाशीर् विश्वरूपात्मा विश्वजित् विजितान्तकः विभवो विभयो वीरो विशोको विजरो चरन् विरागो विरतो संगो विविक्तो वीतमत्सरः विनीये जनता बन्धुर् विलीनाशेषकल्मषः वियोगो योगविद्वान् विधाता
सुविधिः सुधि शांति भाग पृथिवी मूर्ति शांति भाग सलिलात्मकः वायुमूर्तिरसंगात्मा वह्निमूर्तिरधर्मधृक् सुयज्वा यजमानात्मा सुत्वा सूत्रामपूजितः ऋग्विग्यज्ञपतिर्यज्ञो यज्ञाङ्गममृतं हविः व्योममूर्तिरमूर्तात्मा निर्लेपो निर्मलोऽचलः सोममूर्तिः सुसौम्यात्मा सूर्यमूर्तिर्महाप्रभा मन्त्रिविन्मन्त्रिकृन्मन्त्री मन्त्रिमूर्तिरनन्तगः स्वतन्त्रस्तन्त्रिकृत्स्वन्तः कृतान्तान्तः कृतान्तिकृत् कृतीकृतार्थिसकृत्यः कृतिकृत्यः कृतकृतुः नित्यो मृत्युञ्जयो मृत्यु रमृतात्मा मृतोद्भवः ब्रह्मनिष्ठः परं ब्रह्म ब्रह्मात्मा ब्रह्मसम्भवः महाब्रह्मपतिर्ब्रह्मी महाब्रह्मपदीश्वरः सुप्रसन्नः प्रसन्नात्मा ज्ञानिधर्मदमप्रभो प्रशिमात्मा प्रशान्तात्मा पुराणे पुरुषोत्तमः। ओम ह्रीं ह्रीं श्री सविष्टादिशतनाम धारक श्री आदिनाथ जिनेन्द्राय नमो नमः। महाशोकध्वजो शोकः कः सृष्टा पद्मवेष्टरः पद्मीशः पद्मसम्भूतिः पद्मनाभिरनुत्तरः पद्मयोनिर्जगद्योनि हृद्यस्तुत्यस्तुतीश्वरः स्तवनारो ऋषिकेशो जितजेयः कृतप्रियः गणाधिपो गणज्येष्ठो गण्यः पुण्यो गणाग्रणी गुणाकरो गुणाम्भोधिर् गुणज्यो गुणनायकः गुणादरी गुणोच्छेदी निर्गुणः पुण्यगीर्गुणः शरण्यः पुण्यवाक्पूतो वरेण्यः पुण्यनायकः अगण्यः पुण्यधीर्गुण्यः पुण्यकृत् पुण्यशासनः धर्मारामो गुणग्रामः पुण्या पुण्यनिरोधकः पापापीतो विपापात्मा विपाप्मा वीतकल्मषः निर्द्वन्द्वो निर्मदः शान्तो निर्मोहो निरुपद्रवः निर्निमेषो निराहारो निष्क्रियो निरुपप्लवः निष्कलङ्को निरस्तैना निर्धुताङ्गो निराश्रवः विशालो विपलज्योतिरतुलो चिन्तिवैभवः सुसंवृतः सुगुप्तात्मा सुभृत् सुनयतत्त्वविद् एकविद्यो महाविद्यो मुनिः परिवृडः पतिः धीशो विद्यानिधिः साक्षी विनीता विहतान्तकः पिता पिता महापाता पवित्रः पावनो गतिः त्राताभिषग्वरो वर्यो वरदः परमः पुमान् कविः पुराणपुरुषो वर्षीयान् वृषभः पुरुः प्रतिष्ठा प्रसवो हेतुर्भुवनैकपितामहः। ओम ह्रीं ह्रीं श्री महाशोक ध्वजादिशतनाम धारक श्री आदिनाथ जिनेन्द्राय नमो नमः। श्रीवृक्षलक्षणश्लक्ष्णो लक्षण्यः शुभलक्षणः निरक्षः पुण्डरीकाक्षः पुष्कलः पुष्करीक्षणः सिद्धितः सिद्धिसङ्कल्पः सिद्धात्मा सिद्धसाधनः बुद्धिबोध्यो महाबोधि
वर्धमानो महर्तिकः वेदांगो वेदविद्विद्यो जातरूपो विदाम्बरः वेदवेद्यः स्वयं वेद्यो विवेदो वदताम्बरः अनादिनिधनो व्यक्तो व्यक्तवाग्व्यक्तशासनः युगादिकृद्युगाधारो युगादिर्जगदादिजः अतीन्द्रो तीन्द्रियोऽधीन्द्रो महेन्द्रोऽतीन्द्रियार्थधृत् अनिन्द्रियो हमिन्द्राच्यो महेन्द्र महितो महान् उद्भवः कारणं कर्ता पारगो भवतारकः अग्राह्यो गहनं गुह्यं परार्घ्यः परमेश्वरः अनन्तधीरमीयर्तिः रचिन्त्यर्तिः समकृतिः प्राग्रय प्रागृहरोऽभ्यग्रह प्रत्यग्रोऽग्रमोऽग्रजः महातपा महातेजा महोदयको महोदयः महायशा महाधामा महासत्त्वो महाधृतिः महाधैर्यो महावीर्यो महासम्पन् महाबलः महाशक्तिर्महाज्योतिर् महाभूतिर्महाद्युतिः महामतिर् महानीतिर् महाक्षान्तिर्महादयः महाप्राच्यो महाभागो महानन्दो महाकविः महाकीर्तिर् महाकान्तिर्महावपुः महादानो महाज्ञानो महायोगो महागुणः महामहपतिः प्राप्त महाकल्याणपञ्चकः महाप्रभुर्महाप्रातिहार्याधीशो महेश्वरः। ओम ह्रीं ह्रीं श्री वृक्षलक्षणाधिशत्यां धारक श्री आदिनाथजिनेन्द्राय नमो नमः। महामुनिर्महामौनी महाध्यानी महादमः महाक्षमो महाशीलो महायज्ञो महामखः महाव्रतपतिर्मयो महाकान्तिधरोऽधिपः महामैत्री महामेयो महोपायो महोमयः महाकारुणिको मन्ता महामन्त्रो महायतिः महानादो महाघोषो महीच्यो महासाम्पतिः महाध्वरिधरो धुर्यो महौदार्यो महेष्ठवाक् महात्मा महसान्धाम महिषिर्महितोदयः महाक्लेशाङ्कुशः शूरो महाभूतपतिर्गुरुः महापराक्रमो नन्दो महाक्रोधारिपुर्वशी महाभवाब्धिसन्तार महामोहाद्रिसूदनः महागुणाकरः क्षान्तो महायोगीश्वरः शमी महाध्याने पतिर्ध्याता महाधर्मा महाव्रता महाकर्मादिहात्मज्यो महादेवो महेशिता सर्वक्लेशापः साधुः सर्वदोषहरो हरः असंख्येयो प्रमेयात्मा क्षमात्मा प्रशमाकरः सर्वयोगीश्वरो चिन्त्यः श्रुतात्मा विष्टरश्रवः दान्तात्मा दमतीर्थेषु योगात्मा ज्ञानसर्वगः प्रधानमात्मा प्रकृतिः परमः परमोदयः प्रक्षीणबन्धः कामादिः क्षेमकृच्छेमशासनः प्रणवः प्रणयः प्राणः प्राणितः
प्रणतीश्वरः प्रमाणं प्रणतिर्दक्षो दक्षिणोध्वर्युरध्वरः आनन्दो नन्दनो नन्दो वन्द्यो निन्द्योऽभिनन्दनः कामः कामदः काम्यः कामधेनुररिञ्जयः। ओम ह्रीं ह्रीं श्री महामुन्यादिशतनाम धारक श्री आदिनाथ जिनेन्द्राय नमो नमः। असंस्कृत सुसंस्कारः प्राकृतो वैकृतान्तिकृत अन्तिकृतकान्तकुहकान्तश्चिन्तामणिरभीष्टतः अजितो जितकामारी रमितो मितशासनः चितक्रोधो चितामित्रो चितक्लेशो चितान्तकः जिनेन्द्रः परमानन्दो मुनीन्द्रो दुन्दुभेस्वनः महेन्द्रवन्द्यो योगीन्द्रो यतीन्द्रो नाभिनन्दनः नाभियो नाभिजो जातः सुव्रतो मनुरुत्तमः अभेद्यो नित्ययो नाश्वा नधिकोऽधिगुरुः सुधी सुमेधा विक्रमी स्वामी दुराधर्षो निरुत्सुकः विशिष्टः शिष्टभुक्शिष्टः प्रत्ययकामनो नघः क्षीमी क्षेमङ्करो क्षय्यः क्षेमधर्मं प्रतीक्षमी अग्राह्यो ज्ञाननिग्राह्यो ध्यानगम्यो निरुत्तरः सुकृती धातुरिचारः सुनयश्चतुराननः श्रीनिवासश्चतुर्वक्तश्चतुरास्यश्चतुर्मुखः सत्यात्मा सत्यविज्ञानः सत्यवाक् सत्यशासनः सत्याशी सत्यसन्धानः सत्यः सत्यपरायणः स्थेयान् स्थवियान्निधि यान्दवियान् दूरदर्शनः अणोरणीयाननणुर्गुरुराद्यो गरीयसाम् सदा योगः सदा भोगः सदा तृप्तः सदा शिवः सदा गतिः सदा सौख्यः सदा विद्यः सदोदयः सुघोषः सुमुखः सौम्यः सुखदः सुहितः सुहृत् सुगुप्तो गुप्तिभृद्गोप्ता लोकाध्यक्षोदमीश्वरः। ओम ह्रीं ह्रीं श्री असंस्कृतादिशतनाम धारक श्री आदिनाथ जिनेन्द्राय नमो नमः। बृहत् बृहस्पतिर्वाग्मी वाचस्पतिरुदारधी मनीषी धिषणो धीमा चेमुषीषो गिरापतिः नैकरूपो नयोत्तुङ्गो नैकात्मा नैकधर्मकृत् अविच्छीयो प्रतर्क्यात्मा कृतज्ञः कृतलक्षणः ज्ञानिगर्भो दयागर्भो रत्नगर्भ प्रभास्वरः पद्मगर्भो जगद्गर्भो हेमगर्भ सुदर्शनः लक्ष्मीवासी दशाध्यक्षो दृढीयानिनयीशिता मनोहरो मनोज्ञागो धीरो गम्भीरशासिनः धर्मयूपो दयायागो धर्मनेमिर्मुनीश्वरः धर्मचक्रायुधो देवः कर्मिहा धर्मघोषणः अमोघवागमोघाच्यो निर्मलो मोघशासनः सुरूपः सुभगस्त्यागी समयज्ञः समाहितः सुस्थितः स्वास्थ्यभाक्स्वस्थो नीरजस्को निरोद्धवः निर्लीपो निष्कलङ्कात्मा वीतरागो गतस्पृहः
वशीन्द्रियो विमुक्तात्मा निःसपत्नो जितेन्द्रियः प्रशान्तोऽनन्तधामर्षि मङ्गलं मलहानगः। अनिद्रकुपमा भूतो दृष्टिर्दैवमगोचरः अमूर्तो मूर्तिमानेको नैको नानैकतत्त्वदृक् अध्यात्मिगम्युगम्यात्मा योगविद्योगिवन्दितः सर्वत्र गः सदा भावी त्रिकालविषयार्थदृक् शङ्करः शम्वदो दान्तो दमीक्षान्तिपरायणः अधिपः परमानन्दः परात्मज्यः परात्परः त्रिजगद्वल्लभोऽभ्यर्च्य त्रिजगन्मङ्गलोदयः त्रिजगत्पतिपूज्याङ्घ्रिः त्रिलोकाग्रशिखामणिः। ओम ह्रीं ह्रीं श्री बृहदादिशत नामधारक श्री आदिनाथ जिनेन्द्राय नमो नमः। त्रिकालदर्शी लोकेशो लोकधाता तृणवृतः सर्वलोकातिगः पूज्यः सर्वलोकैकसारथिः पुराणः पुरुषः पूर्वः कृतिपूर्वाङ्गवेस्तरः आदिदेवः पुराणाद्यः पुरुदेवोऽधिदेवता युगमुख्यो युगज्येष्ठो युगादिस्थितिदेशिकः कल्याणिवर्णः कल्याणः कल्यः कल्याणलक्षणः कल्याणप्रकृतिर्दीप्तः कल्याणात्मा विकल्मषः विकलङ्कः कलातीतः कलिलग्नः कलाधरः देवदेवो जगन्नाथो जगद्बन्धुर्जगद्विभो जगद्धितैषिलोकच सर्वगो जगदग्रजः चराचरि गुरुर्गोप्यो गूढात्मा गूढगोचरः सत्योजातः प्रकाशात्मा ज्वलज्ज्वलनसत्प्रभः आदित्यवर्णो धर्माभः सुप्रभः कनकप्रभः सुवर्णिवर्णो रुक्माभः सूर्यकोटिसमप्रभः तपनीय निभस्तुङ्गो बालार्काभो नलप्रभः सन्ध्याप्रभभ्रूहिमाभस्तप्तचामीकरच्छविः निष्टप्तकनकच्छायः कनकाञ्चनसन्निभः हिरण्यवर्णः स्वर्णाभः शातिकुम्भनिभप्रभः द्युम्नाभो जातरूपाभस्तप्तजाम्बूनदद्युतिः सुधौतकलधौतश्रीः प्रदीप्तो हाटकद्युतिः शिष्टिष्टः पुष्टिदः पुष्टः स्पष्टः स्पष्टाक्षरक्षमः शत्रुघ्नो प्रतिघुमोघः प्रशास्ता शासितो स्वभुः शान्तिनिष्ठो मुनिज्येष्ठः शिवतातिः शिवप्रदः शान्तिदः शान्तिकृच्छान्तिः कान्तिमान् कामितप्रदः श्रेयो निधिरधिष्ठानः मत्प्रतिष्ठः प्रतिष्ठितः सुस्थिरः स्थावरस्थाणुः प्रथियान् प्रथितः पृथुः। ओम ह्रीं ह्रीं श्री त्रिकालदर्शी नामधारक श्री आदिनाथ जिनेन्द्राय नमो नमः। दिग्वासा वातिरसनो निर्ग्रन्थेषु निरम्बरः निष्किञ्चनो निराशंसो ज्ञानी चक्षुरमुमुः तेजोराशिरनन्तौजा ज्ञानाब्धिः शीलसागरः तेजोमयोमितज्योतिर्ज्योतिमूर्तिस्तमोपः जगच्चूडामणिर्दीप्तः
सर्वान् विघ्नविनायकः कलिघ्नः कर्मशत्रुघ्नो लोकालोकप्रकाशकः अनिद्रालु रतन्द्रालु जागरूकः प्रमामयः लक्ष्मीपतिर्जगज्योतिर्धर्मराजः प्रजाहितः मुमुक्षुर्बन्धिमोक्षज्यो चिताक्षो चितिमन्मथः प्रशान्त रसशैलूषो भव्यपेटकनायकः मूलिकर्ताखिलज्योतिर्मलघ्नो मूलिकारिणम् आप्तो वागीश्वरः श्रेया श्रायसोक्तिर्निरोक्तिवाक् प्रवक्ता वचसामीशो मारचित् विश्वभाववित् सुतनुस्तनु निर्मुक्तः सुगतो हत दुर्नयः श्रीशः श्रीश्रुतिपादाब्जो वीतभीरभयङ्करः उत्सन्नदोषो निर्विघ्नो निश्चलो लोकवत्सलः लोकोत्तरो लोकपते लोकचक्षुरपादितिः धीरधीबुद्धिसन्मार्गः शुद्धः सुनीतिपूतवाक् प्रज्ञापारमितः प्राच्यो यत् नियमितेन्द्रियः भदन्तो भद्रकृद्भद्रः कल्पवृक्षो वरप्रदः समुन्मूलिति कर्माणि कर्मकाष्ठाशुषुक्षणिः कर्मण्यः कर्मठः प्रांशुर्हेयादीयविचक्षणः अनन्तशक्तिरच्छेद्यः त्रिपुरारिस्त्रिलोचनः त्रिनेत्रस्त्र्यम्बकस्त्र्यक्षः केवलज्ञानवीक्षणः समन्तभद्रः शान्तारिर्धर्माचार्यो दयानिधिः सूक्ष्मदर्शी जितानङ्गः कृपालुर्धर्मदेशकः शुभं यो सुखसाद्भूतः पुण्यराशिरनामयः धर्मपालो जगत्पालो धर्मसाम्राज्यनायकः। ओम ह्रीं ह्रीं श्री दिग्वासाद्य स्तोत्रनाम धारक श्री आदिनाथ जिनेन्द्राय नमो नमः। धाम्नां पतितवामुनि नामान्यागमको विदैः समुच्चितान्यनुध्यायन् पुमान् भूतस्मृतिर्भवेत् गोचरोऽपि गिरामासां त्वमवाक्गोचरो मतः स्तोता तथाप्य सन्दिग्धं त्वत्तोऽभीष्टफलं भजेत् त्वमतोऽसि जगद्बन्धुस्त्वमतोऽसि जगद्धिषट् त्वमतोऽसि जगद्धाता त्वमतोऽसि जगद्धितः त्वमेकं जगतां ज्योतिस्त्वं द्विरूपोपयोगभाक् त्वं त्रिरूपैकमुक्त्यङ्गः शुद्धानन्तिचतुष्टयः त्वं पञ्चब्रह्म तत्त्वात्मा पञ्चकल्याणनायकः षड्भेदभावतत्त्वज्ञ त्वं सप्तनयसङ्ग्रहः दिव्याष्टगुणिमूर्तिस्त्वं नवकेवललब्धिकः दशावतारनिर्धार्यो मां पाहि परमेश्वरः युष्मन्नामावलीतृप्त विलसत्स्तोत्रमालया भवन्तं वरिवस्यामः प्रसीदानुग्रहाणिनः। इदं स्तोत्रमनुस्मृत्य पूतो भवति भाक्तिकः यः सम्पाठं पठत्येनं स स्यात् कल्याणभाजनं ततः सदीदं पुण्यार्थी
पठतु पुण्यनिधि पौरुहूतिं श्रियं प्राप्तुं परमामभिलाषुकः स्तुत्वीति मघवादेवं चराचर जगद्गुरुं ततस्तीर्थविहारस्य व्यथातस्तावनामिमां स्तुतिः पुण्यगुणोत्कीर्तिः स्तोता भव्यः प्रसन्नधि निष्ठितार्थो भवान् स्तुत्यः फलं नैश्रेयसं सुखम् यस्तुत्यो चरितात्रयस्य न पुनः स्तोता स्वयं कस्यचित् ध्येयो योगिजनस्य यश्च नितरां ध्याता स्वयं कस्यचित् यो नेत्रन्नयति नमस्कृतिमलं नन्तविपक्षीक्षणः स श्रीमान् जगतां त्रयस्य च गुरुर्देवः पुरुः पावनः तं देवं त्रिदशाधिपाचितपदं घातिक्षयानन्तरं प्रोत्थानन्ति चतुष्टयं जिनमिनं भव्याञ्जनेनामिनं मानस्तम्भविलोकनानत जगन् मान्यं त्रिलोकीपतिं प्राप्ता चिन्त्य बहिः विभूतिमनघं भक्त्या प्रवन्दामहि। इति श्री भगवज्जन सहस्रनाम स्तोत्रम्।